ॐ नमो नारायणाय। समस्तपापनाशक स्तोत्रम्। भगवान श्री वेदव्यास जी द्वारा रचित 18 पुराणों में से एक अग्नि पुराण में अग्निदेव द्वारा महर्षि वशिष्ठ को दिए गए विभिन्न उपदेश हैं। इसी के अंतर्गत इस पापनाशक स्तोत्र के बारे में महात्मा पुष्कर कहते हैं कि मनुष्य चित्त की मलिनता, चोरी, हत्या, परस्त्री गमन आदि विभिन्न पाप करता है, पर जब चित्त कुछ शुद्ध होता है तब उसे इन समस्त पापों से मुक्ति की इच्छा होती है। उस समय भगवान श्री नारायण की दिव्य स्तुति करने से समस्त पापों का प्रायश्चित पूर्ण होता है। इसीलिए इस दिव्य स्तोत्र का नाम समस्त पापनाशक स्तोत्र है। आइए भगवान श्री हरि नारायण की कृपा प्राप्त करने के लिए इस पावन स्तोत्र को श्रवण करते हैं। पुष्करोवाचः विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थं महंकारगतिं हरिं। चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यं शेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद्विष्णुमयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिम्। जगत्यस्मिन् निराधारे मज्जमाने तमस्यथः हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वरं विभो परमात्मन्धोक्षजा। रसिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तस्वर्तिना अकार्यं महदत्युग्रं तच्छमं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्दत्तः पापं प्रश्नयाच्युत। यथा परमेशायाह्मे मद्याह्मे च तथा निशि। कायेन मनसा वाचा कृतं पापं जानता जानता च हृषीकेशं पुण्डरीकाक्ष माधवा। नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरमे हृषीकेश पुण्डरीकाक्ष माधवा। पापं प्रशमयाधत्वं वाकृतं मम माधवा। यद्भुञ्जन् यत्स्वपन् तिष्ठन् गच्छन् जाग्रद् यदा स्थितः। कृतवान् पापमिधाहं कायेन मनसा गिरा। यत्स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं। तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णु यत्पापं तत्प्रणश्यतु यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूर्यस्तत्पदं विष्णु तत्सर्वं समयद्वधम्। पापप्रणाशनं स्तोत्रं या पठेच्छृणुयादपि शारीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनम्। प्रायश्चित्तमिधौ धारां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम्। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थं महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यं शेषेण अनादिनिधनं विभुम्। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद्विष्णुमयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिम्। जगत्यस्मिन् निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वरं विभो परमात्मन्धोक्षजा रसिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत्युग्रं तच्छमं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्दत्तः पापं प्रश्नयाच्युत। यथा परमेशायाह्मे मद्याह्मे च तथा निशि। कायेन मनसा वाचा कृतं पापं जानता जानता च हृषीकेशं पुण्डरीकाक्ष माधवा। नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरमे हृषीकेश पुण्डरीकाक्ष माधवा। पापं प्रशमयादत्वं वाकृतं मम माधवा। यद्भुञ्जन् यत्स्वपन् तिष्ठन् गच्छन् जाग्रद् यदा स्थितः। कृतवान् पापमिधाहं कायेन मनसा गिरा। यत्स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णु यत्पापं तत् प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत् पदं विष्णु तत्सर्वं समयद्वधम्। पापप्रणाशनं स्तोत्रं या पठेच्छृणुयादपि शारीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापगृहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं। प्रायश्चित्तमिधौधानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम्। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थं महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यं शेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद्विष्णुमयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिम्। जगत्यस्मिन् निराधारे मज्जमाने तमस्यथः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं। सर्वेश्वरेश्वरं विभो परमात्मन्धोक्षजा रसिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत्युग्रं तच्छमं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्दत्तः पापं प्रश्नयाच्युत। यथा परमेशायाह्मे मद्याह्मे च तथा निशि। कायेन मनसा वाचा कृतं पापं जानता जानता च हृषीकेशं पुण्डरीकाक्ष माधवा। नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरमे हृषीकेश पुण्डरीकाक्ष माधवा। पापं प्रशमयादत्वं वाकृतं मम माधवा। यद्भुञ्जन् यत्स्वपन् तिष्ठन् गच्छन् जाग्रद् यदा स्थितः। कृतवान् पापमिधाहं कायेन मनसा गिरा। यत्स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु यत्पापं तत् प्रणश्यतु। यत्प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत् पदं विष्णोत् तत्सर्वं समयद्वधम्। पापप्रणाशनं स्तोत्रं या पठेच्छृणुयादपि शारीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं। प्रायश्चित्तमिधौधानां स्तोत्रं व्रतकृते वरं। प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम्। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थं महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यं शेषेण अनादिनिधनं विभुम्। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद्विष्णुमयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिम्। जगत्यस्मिन् निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वरं विभो परमात्मन्धोक्षजा रसिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत्युग्रं तच्छमं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्दत्तः पापं प्रश्नयाच्युत। यथा परमेशायाह्मे मद्याह्मे च तथा निशि। कायेन मनसा वाचा कृतं पापं जानता जानता च हृषीकेशं पुण्डरीकाक्ष माधवा। नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरमे हृषीकेश पुण्डरीकाक्ष माधवा। पापं प्रशमयादत्वं वाकृतं मम माधवा। यद्भुञ्जन् यत्स्वपन् तिष्ठन् गच्छन् जाग्रति यदा स्थितः। कृतवान् पापमिधाहं कायेन मनसा गिरा। यत्स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु। यत्पापं तत् प्रणश्यतु यत्प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं। सूर्यस्तत्पदं विष्णु तत्सर्वं समयद्वधम्। पापप्रणाशनं स्तोत्रं या पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनम्। प्रायश्चित्तमिधौधानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम्। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थं महङ्कारगतिं हरिम्। चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यं शेषेण अनादिनिधनं विभुम्। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद्विष्णुमयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिम्। जगत्यस्मिन् निराधारे मज्जमाने तमस्यथः हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरेश्वरं विभो परमात्मन्धोक्षजा रसिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत्युग्रं तच्छमं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्दत्तः पापं प्रश्नयाच्युत। यथा परमेशायाह्मे मद्याह्मे च तथा निशि। कायेन मनसा वाचा कृतं पापं जानता जानता च हृषीकेशं पुण्डरीकाक्ष माधवा। नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरमे हृषीकेश पुण्डरीकाक्ष माधवा। पापं प्रशमयाधत्वं वाकृतं मम माधवा। यद्भुञ्जन् यत्स्वपन् तिष्ठन् गच्छन् जाग्रति यदा स्थितः। कृतवान् पापमिधाहं कायेन मनसा गिरा। यत्स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तना। परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु। यत्पापं तत्प्रणश्यतु यत्प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं। सूर्यस्तत्पदं विष्णु तत्सर्वं समयद्वधम्। पापप्रणाशनं स्तोत्रं या पठेच्छृणुयादपि शारीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं। प्रायश्चित्तमिधौ धारां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम्।